यज्ञोपवीतार्थं पुष्पं समर्पयामि। पूर्णाहुतिदेवताभ्यो नमः। श्रीगन्धान् धारयामि। पूर्णाहुतिदेवताभ्यो नमः। हरिद्राचूर्णं समर्पयामि। पूर्णाहुतिदेवताभ्यो नमः। कुङ्कुमं समर्पयामि। पूर्णाहुतिदेवताभ्यो नमः। पुष्पैः पूजयामि। ॐ ज्ञानिनामपि चेतांसि देवी भगवती हि सा बलादाकृष्य मोहाय महामाया प्रयच्छति। दुर्गे स्मृता हरसि भीतिमशेषजन्तोः स्मस्ते स्मृतामतिमतीवशुभां ददासि। दारिद्र्यदुःखभयहारिणिकात्मजन्या सर्वोपकारकरणाय सदार्द्रचित्ता सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोस्तुते। शरणागतदीनार्ता परित्राणपरायणे सर्वस्यार्तिहरे देवी नारायणि नमोस्तुते। सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते सर्वव्यस्त्राहिनो देवी दुर्गे देवी नमोस्तुते। रोगानशेषान्नपहंसि तुष्टास्तुकामान् सकलानभीष्टान् त्वामाश्रितानां विपन्नराणां त्वामाश्रिताख्याश्रयितां प्रयान्ते सर्वबाधा प्रशमनं त्रैलोक्यस्याखिलेश्वरी। एवमेव त्वया कार्यम् अस्मद्वैरिविनाशनम् अन्तःशत्रुविनाशनम्। पूर्णाहुतिदेवताभ्यो धूपम् आग्रापयामि। पूर्णाहुतिदेवता प्रीत्यर्थं चित्करानन्द दीपं दर्शयामि। पूर्णाहुतिदेवता प्रीत्यर्थं नैवेद्यम् ॐ भूर्भुवस्सुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। सत्यं तत्तेन परिसिञ्चामि। अमृतमस्तमृतोपस्तरणमसि। पूर्णाहुतिदेवता प्रीत्यर्थं नानाविधफलं निवेदयामि। ॐ प्राणाय स्वाहा। ॐ अपानाय स्वाहा। ॐ व्यानाय स्वाहा। ॐ उदानाय स्वाहा। ॐ समानाय स्वाहा। ॐ ब्रह्मणे स्वाहा। मध्ये मध्ये अमृतपानीयं समर्पयामि। अमृताभिधानमि सुप्तरा पोषणं कल्पयामि। हस्तौ प्रक्षालयामि। पादौ प्रक्षालयामि। शुद्ध आचमनीयं समर्पयामि। पूर्णाहुतिदेवता प्रीत्यर्थं नैवेद्यानन्तरं बाक्स्लो वक्तुं पूर्णाहुतिदेवता प्रीत्यर्थं ताम्बूलं समर्पयामि। ఇందులో ఉంది చూడండి తాంబూల చర్వణానంతరం